अष्टाध्यायी जगन्माता यस्य चित्तात् समुत्थिता लोकानामुपकाराय तस्मै पाणिनये नमः। नमः सर्वेभ्यः संस्कृतानुरागिभ्यः। मित्राणि भवतां समेषां हार्दं हार्दं स्वागतम्। अधुना वयं प्रश्नोत्तरीं पश्यामः। एसएसबी लेक्चरशिप निमित्तं यः पाठ्यक्रमः उद्दिष्टः वर्तते तस्मिन् पाठ्यक्रमे यूनिट 3 मध्ये ये व्याकरणंशाः निर्दिष्टाः तानेव अंशान् आदाय केचन प्रश्नाः अत्र समाविष्टाः वर्तन्ते। एते प्रश्नाः भवतां कृते अवश्यम् उपयोगिनः स्युः इति मन्ये। चलतु आरभामहे। प्रथमः प्रश्नः अस्ति विभक्तिः कतिधा। अत्र विभक्तिः कतिधा इति प्रश्नः वर्तते। तर्हि वयं जानीमः विभक्तिः सप्तधा विभज्यते, प्रथमा द्वितीया तृतीया एवं क्रमेण। परन्तु अत्र विकल्पाः सन्ति द्विधा, त्रिधा, चतुर्धा, पञ्चधा इति। तर्हि एतस्य सम्यक् उत्तरं भवति द्विधा। द्विधा विभज्यते विभक्तिः, यथा कारकविभक्तिः, उपपदविभक्तिश्च। तदनन्तरं प्रश्नः अस्ति माता कृष्णं गोकुलं गमयति। कृष्णः गोकुलं गच्छति, माता कृष्णं गोकुलं गमयति। अस्मिन् वाक्ये कृष्णं कीदृशः कर्ता। अत्र विकल्पाः सन्ति कर्मकर्ता, शुद्धकर्ता, हेतुकर्ता, न किमपि। तर्हि एतस्य सम्यक् उत्तरं भवति कर्मकर्ता। कर्तुः कति भेदाः सन्ति। तत्र कर्ता कतिधा विभज्यते। कर्तुः तत्र भेदत्रयम् अस्ति। तर्हि एतस्य सम्यक् उत्तरं भवति त्रयः। के के तत्र भेदाः सन्ति, यथा शुद्धकर्ता, हेतुकर्ता, पुनः कर्मकर्ता, एवं भेदत्रयं वर्तते। अध्यापकः छात्रं पाठयति इत्यत्र अध्यापकः कीदृशः कर्ता। छात्रः पठति, अध्यापकः छात्रं पाठयति। अत्र अध्यापकः कीदृशः कर्ता। तर्हि अध्यापकः हेतुकर्ता वर्तते। एतस्य अपरं नाम प्रयोजककर्ता इति वक्तुं शक्नुमः। अभिधाने तु कर्तरि का विभक्ति भवति। अभिधानं नाम उक्तं, प्रधानं। यदा कर्ता प्रधानः भवति, अभिहितः भवति, तदानीम् अभिधाने कर्तरि का विभक्ति भवति। अभिधाने कर्तरि प्रथमा विभक्ति भवति। उक्ते कर्तरि प्रथमा, अनुक्ते कर्तरि तृतीया। तदनु प्रश्नः अस्ति इप्सितकर्मणः भेदाः कति। इप्सितकर्म, कर्तुरीप्सिततमं कर्म इति सूत्रेण यस्य कर्मसंज्ञा विधीयते तस्य इप्सितकर्मणः कति भेदाः सन्ति इति प्रश्नः। तर्हि इप्सितकर्मणः कति भेदाः इति चेत् तत्र वाक्यपदीये उक्तं वर्तते इप्सितकर्मणः भेदत्रयम् अस्ति। यथा निवर्त्यकर्म, विकार्यकर्म, पुनः प्राप्यकर्म। तर्हि इप्सितकर्मणः कति भेदाः वर्तन्ते। त्रयः भेदाः सन्ति। तन्तून् पटं करोति। अत्र कीदृशं कर्म। तन्तून् पटं करोति, अत्र कीदृशं कर्म वर्तते। अत्र प्रकृतेः पुनः विकृतेः उभयोः ग्रहणं कृतं वर्तते। यदा प्रकृत्या सह विकृतिः प्रवर्तते तदानीं वयं विकार्यकर्म इति वक्तुं शक्नुमः। तर्हि एतस्य सम्यक् उत्तरं भवति विकार्यम्। इप्सितकर्मणं विहाय, कर्म विहाय तत्र इतोपि चत्वारः भेदाः सन्ति कर्मणः। यथा उदासीनं, द्वेष्यम्, अविवक्षितम्, अन्यपूर्वकं च। तर्हि अत्र कर्म वर्तते विकार्यकर्म। तन्तुन् पटं करोति। परन्तु अत्र तन्तुन् पटं करोति इत्यत्र विकार्यकर्म यदस्ति तत् कर्म इप्सितकर्मणः एव भेदत्वेन परिगण्यते, न तु अनिप्सित। कर्णाभरणं करोति। कर्णाभरणं नाम कुण्डलं करोति इति पुस्तकेषु वर्तते। कुण्डलं करोति, कर्णाभरणं करोति। कर्णाभरणं किं, विकृतिः अस्ति। तर्हि एतस्य कर्णाभरणस्य प्रकृतिः का, सुवर्णम्। अत्र प्रकृतिः न उक्ता, अतः केवलं विकृतिः उच्यते। तर्हि अत्र कीदृशं कर्म अस्ति। कर्णाभरणं करोति इत्यत्र निवर्त्यं कर्म अस्ति। रूपं पश्यति, अत्र कीदृशं कर्म। रूपं पश्यति, तर्हि अत्र रूपं पश्यति इत्यत्र प्राप्यं कर्म अस्ति। अन्यपूर्वककर्मणः उदाहरणम् अस्ति। बलिं याचते वसुधां, मातरं स्मरति, पायसं पचति, अक्षान् दिव्यति,
अन्यपूर्वककर्म कथं भवति? यथा अन्यैः नियमैः यदि अन्यस्य कारकस्य कर्मसंज्ञा विधीयते तत्र अन्यपूर्वककर्म भवति। यथा क्रुधद्रुहोरुपसृष्टयोः कर्म इति। पुनः अधिसिंस्थासां कर्म उपान्वध्यायं वशः अभिनिविशश्च दिवः कर्म च। तर्हि अत्र अक्षान् दिव्यति इति उत्तरं सम्यक् भवति। अक्षान् दिव्यति, अक्षैः दिव्यति, उभयोः अपि साधुत्वम् अस्ति, परन्तु अत्र कर्मसंज्ञा भवति, तेन कारणेन एतत् अन्यपूर्वकं कर्म वर्तते। अत्र कर्म वर्तते ग्रामं सेना अधिवसति, अधि उपसर्गयोगेन अत्र वशधातोः प्रयोगः अस्ति, तेन कारणेन अत्र ग्रामम् इति भवति। तर्हि अत्र कर्म कीदृशमस्ति ग्रामम् इति? एतत् वर्तते अन्यपूर्वकं कर्म। अविवक्षितकर्मणः उदाहरणं नास्ति इति पृच्छति। अविवक्षितकर्मणः वृक्षम् अवचिनोति फलानि, गां दोग्धि पयः, ग्रामम् अजां हरति, मृदं कुम्भं करोति। तर्हि एतस्य सम्यक् उत्तरं भवति मृदं कुम्भं करोति। अत्र मृदं कुम्भं करोति इत्यत्र कर्म वर्तते विकार्यं कर्म। अन्यत्र तु त्रिषु अपि उदाहरणेषु अविवक्षितकर्मणः उदाहरणम् अस्ति। अतः प्रश्नः अस्ति किम् उदाहरणं नास्ति, तर्हि अन्तिमः एव विकल्पः सम्यक् वर्तते, यतोहि अविवक्षितकर्म अकथितं च सूत्रेण एव विधीयते। अनिप्सितकर्मणः संख्या का इति प्रश्नः। अनिप्सितकर्म यत् वर्तते तथा युक्तं च अनिप्सितम् इति सूत्रेण यस्य कर्मसंज्ञा भवति तत् अनिप्सितकर्म कतिधा विभज्यते? अनिप्सितकर्मणः तत्र भेदद्वयम् अस्ति। यथा उदासीनं कर्म, द्वेष्यकर्म, तर्हि अनिप्सितकर्मणः संख्या का अस्ति? द्विः। चौरान् पश्यति, अत्र कर्म वर्तते वस्तुतः ग्रामं गच्छन् चौरान् पश्यति, यतोहि चौरः इति निन्दनीयः अस्ति, अतः कोऽपि द्रष्टुं न इच्छति, अतः इप्सितं कर्म न भवति एतत्। यदा कश्चित् ग्रामं गच्छति, चौरः यदि मार्गे अस्ति, अनिच्छन् अपि ग्रामगमनवेलायां सः चौरं पश्यति, तर्हि चौरान् पश्यति इत्यत्र इतोपि अंशः एकः गम्यमानः वर्तते। ग्रामं गच्छन् चौरान् पश्यति, अत्र कर्म कीदृशं? तर्हि चौरान् इति पदे कीदृशं कर्म? यतोहि अनिप्सितकर्म अस्ति, तर्हि अनिप्सितकर्मणः भेदद्वयम्, उदासीनं द्वेष्यं। यतोहि चौरः निन्दनीयः, अतः अत्र द्वेष्यं कर्म भवति। तदनन्तरं प्रश्नः अस्ति प्राप्तानन्दः। अत्र कर्मणः अभिधानं वर्तते। प्राप्तानन्दः तत्र अभिधानं च प्रायेण कृत् तिङ् कृत् तद्धित समासैः भवति, निपातेन अपि क्वचित् अभिधानं भवति। तर्हि प्राप्तानन्दः इत्यत्र केन अभिधानं वर्तते? कृता तिङ्गा तद्धितेन समासेन। अत्र समासेन एव कर्मणः अभिधानं भवति। प्राप्तः आनन्दः यं सः प्राप्तानन्दः समासवृत्तेः उदाहरणम् अस्ति। शतेन क्रीतः सत्यः कर्मणः अभिधानं वर्तते। शतेन क्रीतः, अत्र शत इति पदात् तद्धितप्रत्ययः प्रयुक्तः अस्ति, तेन सत्यः इति वयं वक्तुं शक्नुमः। सत्यः आसन्दः, यतोहि आसन्दस्य मूल्यं 100 रूप्यकाणि। तर्हि सत्यः इत्यत्र अभिधानं केन वर्तते? तद्धितेन वर्तते। कति कारकाणि परतन्त्राणि भवन्ति? तत्र स्वतन्त्रः कर्ता इति अनेन सूत्रेण कर्तुः स्वातन्त्र्यं विवक्षितम् अस्ति। यदि 6 कारकाणि सन्ति, कर्ता कर्म च करणं सम्प्रदानं तथैव च अपादानाधिकरणम् इत्याहुः कारकाणि 6, तेषु 6 अपि कारकेषु यदि एकः स्वतन्त्रः इति उच्यते, तर्हि अन्यानि कारकाणि परतन्त्राणि एव। तर्हि परतन्त्राणि कारकाणि कति? 5। कर्मणः कति भेदाः सन्ति? तत्र कर्मणः भेदानां विषये यदि प्रश्नः आगच्छति, तर्हि कर्मणः साक्षात् कति भेदाः वर्तन्ते? 7 भेदाः सन्ति। कर्मणः 7 भेदाः वर्तन्ते। तत्र ईप्सितकर्मणः भेदत्रयम्, अनीप्सितकर्मणः भेदद्वयं, पुनः अविवक्षितकर्म, अन्यपूर्वककर्म इति 7 भेदाः सन्ति। तत्र 5 छात्राः पुस्तकं पठन्ति। अत्र वचनमात्रे प्रथमा वर्तते। कुत्र? तत्र 5 छात्राः पुस्तकं। तर्हि अत्र वचनं नाम किं? संख्या इति भट्टोजीदीक्षितेन साक्षात् वृत्तोऽपि उल्लिखितम् अस्ति। अतः संख्यापदं यत्र अस्ति तत्र यदि प्रथमा विधीयते, तर्हि तत्र वचनमात्रे प्रथमा भवति। तर्हि 5 इति पदे
वचनमात्रे प्रथमा। अनियतलिङ्गानां प्रथमा भवति। अनियतलिङ्गाः के शब्दाः भवन्ति? न नियतम् अनियतं नाम अनिश्चितं विशेषणानाम् अनियतलिङ्गत्वेन परिगणनं भवति। तर्हि तेषां प्रथमा विभक्तिः केन भवति? प्रातिपदिकार्थमात्रे, लिङ्गमात्राधिक्ये, वचनमात्रे, परिमाणमात्रे। गतवर्षे अपि प्रश्नपत्रे आसीत् तटः तटी तटम् इति अत्र प्रथमा कस्मिन् मात्रे भवति? तर्हि एतस्य उत्तरं भवति लिङ्गमात्राधिके। सुन्दरः सुन्दरी सुन्दरम्, उत्तमः उत्तमा उत्तमम् एतादृशानां विशेषणपदानाम् अनियतलिङ्गत्वेन परिगणनं भवति। तेषां प्रथमा विभक्तिः लिङ्गमात्राधिक्ये एव भवति। तर्हि एतस्य उत्तरं भवति लिङ्गमात्राधिक्ये। एवम् एते प्रश्नाः भवतां परीक्षायै उपयोगिनः वर्तन्ते। एवं प्रकारेण भवतां प्रस्तुतिः भवेत्। यदि भवन्तः एवं प्रस्तुतिं कुर्वन्ति तर्हि अवश्यं सफलाः भविष्यन्ति इति तत्र सन्देहस्य लेशोऽपि नास्ति। अतः भवन्तः अवश्यं प्रयासं कुर्वन्तु, सफलाः भवन्तु इति मदीया शुभकामना वर्तते भवद्भ्यः। पश्यामः अग्रेपि एतादृशानां प्रश्नानाम् अवलोकनेन भवतां प्रस्तुतिः कथं त्वरान्विता भवति।